पुरुषसूक्तम्। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो कृत्वा अत्यतिष्ठत् दशाङ्गुलम्। योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम्। योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम्। वृत्तिसारूप्यमितरत्र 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 योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम्। योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम्। वृत्तिसारूप्यमितरत्र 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 वृत्तयः पञ्चतयः क्लिष्टाक्लिष्टः। वृत्तयः पञ्चतयः क्लिष्टाक्लिष्टः। प्रमाण विपर्यय विकल्पनिद्रा स्मृतयः। प्रमाण विपर्यय विकल्पनिद्रा स्मृतयः। योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम्। योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम्। वृत्तिसारूप्यमितरत्र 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 प्रत्यक्ष अनुमानागमाः प्रमाणानि। प्रत्यक्ष अनुमानागमाः प्रमाणानि। विपर्ययः मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम्। विपर्ययः
शून्यः विकल्पः शब्दज्ञानानुपाते वस्तु शून्यः विकल्पः अभाव प्रत्यय आलम्बना वृत्तिनेत्रा अभाव प्रत्यय आलम्बना वृत्तिनेत्रा अनुभूतविषया असम्प्रमोषः स्मृतिः अभ्यास वैराग्याभ्याम् तन्निरोधः योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् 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 वृत्तिसारूप्यमितरत्र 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 योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारूप्यमितरत्र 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 वृत्तयः पञ्चतयः क्लिष्टाक्लिष्टः वृत्तयः पञ्चतयः क्लिष्टाक्लिष्टः प्रमाण विपर्यय विकल्पनिद्रा स्मृतयः प्रमाण विपर्यय विकल्पनिद्रा स्मृतयः योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम्
योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारूप्यमितरत्र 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 योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारूप्यमितरत्र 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 वृत्तयः पञ्चकय्यः क्लिष्टाक्लिष्टः वृत्तयः पञ्चकय्यः क्लिष्टाक्लिष्टः प्रमाण विपर्यय विकल्पनिद्रा स्मृतयः प्रमाण विपर्यय विकल्पनिद्रा स्मृतयः योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारूप्यमितरत्र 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 प्रत्यक्ष अनुमानागमाः प्रमाणानि प्रत्यक्ष अनुमानागमाः प्रमाणानि विपर्ययः मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् विपर्ययः मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् शब्दज्ञानो अनुपाति वस्तुशून्यः विकल्पः शब्दज्ञानो अनुपाति वस्तुशून्यः विकल्पः अभाव प्रत्यय आलम्बना वृत्तिनेत्रा
असम्प्रमोषः स्मृतिः अभ्यास वैराग्याभ्यां तद्निरोधः योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् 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 वृत्तिसारूप्यमितरत्र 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 योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारूप्यमितरत्र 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 वृत्तयः पञ्चकय्यः क्लिष्टाक्लिष्टः वृत्तयः पञ्चकय्यः क्लिष्टाक्लिष्टः प्रमाण विपर्यय विकल्पनिद्रा स्मृतयः प्रमाण विपर्यय विकल्पनिद्रा स्मृतयः योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारूप्यमितरत्र वृत्तिसारूप्यमितरत्र वृत्तिसारूप्यमितरत्र
शब्दज्ञानानुपाते वस्तु शून्यः विकल्पः अभाव प्रत्यय आलम्बना वृत्तिनेत्रा अभाव प्रत्यय आलम्बना वृत्तिनेत्रा अनुभूतविषया असम्प्रमोषः स्मृतिः अभ्यास वैराग्याभ्यां तद्निरोधः योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् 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 वृत्तिसारूप्यमितरत्र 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 योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् योगश्चित्तवृत्तिनिरोध तदा द्रष्टुः स्वरूपे अवस्थानम् वृत्तिसारूप्यमितरत्र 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 कर्पूरगौरं करुणावतारम् संसारसारं भुजगेन्द्रहारम् सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारम् संसारसारं भुजगेन्द्रहारम् सदा वसन्तं हृदया